निर्नासरूपं महादेवं त्रिगुणसुन्दरं देवरात्रि यमवल्लभाय रूपं सर्वदेवन्दकारूपायणं ब्रह्मण्डकाली महाकालरूपं प्रदायिनीं शिवदेवं महाविष्णु अवतारप्रियवल्लभाग्नीं त्रिशूलवादे महादेवन्दककृपानन्दवादे वेदवक्त्रास्वरूपं पुरायणरूपे सर्वनाथम् एकवल्लभास्वरूपं देवरुद्रकृपायणरूपं शिवकार्यरूपं सर्वादेवन्दकप्रदायनं देव अमृतरूपं सर्वदेवान्तकरूपासनं यक्षमानं गन्धर्वदेवस्वरूपं महादेवन्दकं त्रिशूलधारणं देवासनं देवरूपन्दकं दिन्नास्वरूपं धर्मासक्तं द्रवायनम् अहोरं प्रदान्तं सर्वदेवं विद्यानन्दकं विद्यानन्दं शुभं कुङ्कुमर्चनप्रियवादं धर्मादिविद्यं श्रीकाशीक्षेत्रभारूपं महादेवं देवं त्रिबन्धारूपं प्रतिज्ञानं सर्वादेवन्दकरूपं श्रीक्षेत्रभाराय क्षेत्ररूपाय क्षेत्रफलन्दाय रूपं श्रीकालभैरवानुग्रहप्रतिज्ञारूपं तरान्द्रहं धर्मदेवतां श्रीकालभैरवानुग्रहपूजान्तप्रदायनं श्रीदेवतां देवतां देवानुग्रहप्रतिज्ञारूपं प्रत्यङ्ग्रौपावन्यप्रतीशान्तरूपायणं ब्रह्मण्डकरात्रेमस्वरूपं मदीव्यामावर्तं प्रदायनं रौद्रं सुपादं प्रतिविद्यां रूपान्तं सभादिव्यप्रदं विदर्भरूपं सर्वदेवं सर्वादेवन्दकृपानन्दकं श्रीदेवं अहोधनं प्रदायनं देवस्रूपायणं कृपणन्दारूपं सर्वदेवं सर्व अक्षूरप्रदायनं वेदारूपं वेदप्रदिश्यं सर्वादेवन्दकरूपादनं प्रतिविद्यां महाविद्याय सिद्धविद्याय मूर्तपूजन्तप्रदायनरूपिण्य शिवदेवं शिवदानं शिवदेवत्यं प्रविद्याय मन्त्रम् अंतर उपासन महादेव सुकन्यादं प्रदायरूपं शन्तनाभिषेकं सदानन्द प्रदायमान्दा प्रतीक्षं सर्वादेवन्दक प्रदायनं नीलकण्ठादेवनं प्रदायन्दस्वरूपायनं मृगानं प्रदायनं प्रतीक्षं प्रमादं प्रदायिनी ब्रह्मण्डकरूपिणी ब्रह्मण्डककृपानन्दरूपायिनी सर्वादेवन्दकनिग्रहविलक्षणप्रदान्दकरूपण्यप्रदायिनी वेदारूपिणी सर्वानन्द्रियाणं धनुर्नित्यं हृदायिनी शिवदेवं शिवधर्मद्रिशूलप्रदायन कोरवल्लवा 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 देवरूपायिन देवादिदेवा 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 देविन्दप्रदायिनी घोरपादनं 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 देवज्ञानरूपे सर्वदेवतां देवतां देवतां महादेवतां देवतां प्रदायिने कृपानन्दवोडं सर्वादिन्दप्रतिविद्याम् उपद्यप्रदायिनी प्रदायिनी सर्वदेवन्दप्रतिष्ठं शान्तरूपं महादेवन्दप्रतिष्ठान्तरूपिणे शुभमन्त्रा